हरिः ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशस्य षष्ठं दिनम्। अत्र लघुसिद्धान्तकौमुदी वा भवतु, तत्र यः कोऽपि वा ग्रन्थः भवतु, तत्र ग्रन्थ अध्ययनात् पूर्वम् अस्माभिः किञ्चित् ज्ञातव्यं भवति। तत्तु अनुबन्धचतुष्टयम् इति उच्यते. So there are 4 anubandhas we have to learn before we start with any grantha adhyayanam. तत्तु अनुबन्धचतुष्टयं तु यथा मङ्गलाचरणं भवति तद्वत् एव तस्मात् पूर्वमेव अस्माभिः करणीयम् अनुबन्धचतुष्टयम् इति. अनुबन्धचतुष्टयं न केवलं ग्रन्थाध्ययने यत्किमपि वयं कार्यं कुर्मः तत्रापि अनुबन्धचतुष्टयं भवति इति मम अभिप्रायः. तत्र अनुबन्धचतुष्टयम् इत्युक्ते अत्र यदि ग्रन्थः लघुसिद्धान्तकौमुदी इति ग्रन्थः भवति, अयं ग्रन्थः किमर्थम् इति प्रश्नः भवति. तत्र ग्रन्थे कः विषयः वर्तते, ग्रन्थपठनेन कः लाभः, किं प्रयोजनं भवति इति प्रश्नः भवति. नो चेत् मया एतं ग्रन्थं पठितुं शक्यते वा इति. एवम् अत्र अस्य ग्रन्थस्य अध्येता भवितुम् अर्हामि वा इति प्रश्नः तत्र भवति. सो तत्र प्रथमम् अनुबन्धचतुष्टयम् यदि वयं पश्यामः तदानीं तत्र स्पष्टता भवति. अयं ग्रन्थः किमर्थः, पुनः अस्य ग्रन्थस्य प्रयोजनं किं वर्तते, पुनः कः इमं ग्रन्थम् अध्येतुं शक्नुयात्, एतत् सर्वं तत्र अनुबन्धचतुष्टये भवति. तत्र अनुबन्धचतुष्टयम् इत्युक्ते तत्र 4 अनुबन्धाः भवन्ति. अधिकारी, विषयः, प्रयोजनं, सम्बन्धः, एवम् अनुबन्धाः 4 भवन्ति. अत्र अधिकारी इत्युक्ते ग्रन्थस्य अध्येता एव तत्र अधिकारी इति उच्यते. यः ग्रन्थं पठितुम् इच्छति सः अधिकारी. अत्र यः ग्रन्थं पठति सः अधिकारी इति उच्यते. अत्र बालकः, छात्रः एव अत्र अधिकारी इति उच्यते. विषयः इत्युक्ते ग्रन्थे कः विषयः वर्तते. सो वाट् इस् इट्स् अ सब्जेक्ट् मैटर्. कः विषयः ग्रन्थे वर्तते इति विषयः. प्रयोजनम्, अत्र ग्रन्थ अध्ययनेन किं प्रयोजनं भवति इति तृतीयः अनुबन्धः. तद्वदेव सम्बन्धः. अत्र सम्बन्धः इत्युक्ते येषां मध्ये अधिकारी विषय प्रयोजनानां मध्ये कः सम्बन्धः वर्तते. अत्र अधिकारी विषययोः कः सम्बन्धः, नो चेत् विषयप्रयोजनयोः कः सम्बन्धः, नो चेत् तेषां त्रयाणां मध्ये कः सम्बन्धः, एवं तत्र कश्चन सम्बन्धः तत्र उच्यते. एवम् अत्र अधिकारी इति पश्यामश्चेत् लघुसिद्धान्तकौमुदीं पठितुं कः अर्हति इति प्रश्ने कृते तत्र अधिकारी कः भवति इति चेत् अयमेव अधिकारी भवति यः अधीतकोशादिः अनधीतव्याकरणः जिज्ञासुः बालः. अत्र 4 पदानि सन्ति. अधिकारी कः भवितुम् अर्हति, अधीतकोशादिः अनधीतव्याकरणः जिज्ञासुः बालः. अत्र अधीतकोशादिः, कोशादीन् ग्रन्थान् अधीतवान् इति अधीतकोशादिः. सो कोशादयः ग्रन्थाः अधीताः येन सह अधीतकोशादिः इति उच्यते. सो one who has learned the kosha and other granthas is adhitakoshadihi. Anadhitavyakaranaha, व्याकरणं न अधीतवान्, व्याकरणम् अनधीतं येन सह अनधीतव्याकरणः. One who does not learn व्याकरणम्. and जिज्ञासुः, ज्ञातुम् इच्छा यस्य अस्ति सः जिज्ञासुः. अत्र जिज्ञासुः इति उच्यते. बालः, अत्र अस्मिन् शास्त्रे बालः, अत्र वयसा इति बालः न, अस्मिन् शास्त्रे यः बालः. अत्र अधीतकोशादिः इत्युक्ते तेन ज्ञायते यः सरलसंस्कृतेन सम्भाषणं कर्तुं शक्नोति. इत्युक्ते सरलसंस्कृतेन दोषं विना सम्भाषणं कर्तुं यः शक्नोति
सः अधीतकोशादिः अत्र कोशं द्रष्टुं सः शक्नोति कोशाधारेण कोशसदृशानि पुस्तकानि सदृशान् ग्रन्थान् आधारीकृत्वा यः सम्यक् संस्कृतेन सम्भाषणं कर्तुं शक्नोति सः अधीतकोशादिः इति उच्यते। अनधीतव्याकरणः यद्यपि सः सरलसंस्कृतं सम्भाषणं कर्तुं शक्नोति सम्यक् वाक्यनिर्माणं कर्तुं शक्नोति तथापि व्याकरणं सः न जानीयात् सः व्याकरणम् अधीतवान् न भवतु इत्युक्ते व्याकरणं नाम अत्र शास्त्रम् अत्र व्याकरणशास्त्रे न प्रविष्टः इति। यदि यः कोऽपि सिद्धान्तकौमुदीम् अधीत्य अत्र आगत्य लघुसिद्धान्तकौमुदीं पठामि इति तथा मा भवतु। अत्र यदि व्याकरणशास्त्रस्य ज्ञानं यस्य नास्ति सः अनधीतव्याकरणः। So you should not have studied Kashika, or you should not have studied Bala Manorama or any other granthas in the Vyakarna, and you shouldn't start with the Laghu Siddhanta Kaumudi. And the Jignasu, Yaha is Adhita Koshadi is the lower limit. So at least you should know the basic Sanskritam very well. And Anadhita Vyakarna, you should not learn very much as well. So it's a lower and the higher limits. And between that, one who is in Jignasu, Vyakarnam Jignasu, Saha Arhati, Saha Adhikari Bhavati iti atra ashayah. Punaha Balaha itukte Buddhya Balaha, Dhiya Balaha iti Balaha. Punaha Vishyaha, atra Asmin Laghusiddhanta Kaumudi Granthe, Kaha Vishyaha Vartate, Laghavaha Vyakarna Siddhantaha Pratipadyattvena Vishyaha Vartante. Atra Lagavaha Vyakarna Siddhantaha. So it's a very simple and crisp Vyakarna Siddhantas are there. And Pratipadyattvena Vishyaha. All these things are very crystal clear. It's a Spashtatvena Vishyaha Atra Santi. Ke Vishyaha Vyakarna Siddhantaha. Kidrishaha te Lagavaha Siddhantaha. So te Saha eva Atra Laghu Siddhanta Kaumadyaha Vishyaha Bhavati. Punaha Prayojanam. ग्रन्थस्य पठनेन किं प्रयोजनम् इति चेत् पाणिनीयव्याकरणे प्रवेशार्थं स्वल्पानां वैयाकरणसिद्धान्तानाम् अवगमनम्। अत्र पाणिनीयव्याकरणे प्रवेशं कर्तुं येषां सिद्धान्तानाम् अपेक्षा भवति तेषां सिद्धान्तानां सम्यक् अवगमनं भवति, सम्यक् तेषां ज्ञानं भवति इति अस्य ग्रन्थस्य प्रयोजनं भवति। पाणिनीयव्याकरणे प्रवेशार्थं स्वल्पानां वैयाकरणसिद्धान्तानाम् अवगमनम् एव अस्य ग्रन्थस्य प्रयोजनम्। अत्र सम्बन्धः कः? अत्र बोध्यबोधकभावः। अत्र अस्य ग्रन्थस्य तथा अस्य विषयस्य च कः सम्बन्धः? So we have the Vishaya, we have subject matter, we know who has to read and we know what is the benefit of reading it. And why we have to choose Laghu Siddhanta Kaumudi? Why only Laghu Siddhanta Kaumudi? Tatra bodhya bodhaka bhavaha. Atra bodhyaha itukte vishyaha. Atra yaha vishyaha jnatavyaha vartate. Saha vishyaha bodhyaha iti uchyate. Bodhakaha. Yaha tam vishayam samyak bodhayati. Saha bodhakaha. Atra bodhakaha itukte grantaha. Atra bodhyaha iti vishyaha. Bodhakaha iti grantaha. Atra anayoho madhye. Vishaya grantayoho madhye. Bodhya bodhaka bhavaha vartate iti atra sambandha. So why we have to learn? Because the Laghu Siddhanta Kaumudi, the grantha, teaches the concepts of this Vishaya. I mean, it teaches all the Vishaya in an easier way. That's the reason why we have to read this grantha. So this is very important. We should know whether we are really meeting this criteria of this Adhikari given here. So if you are, that's why I kept the minimum prerequisite as those who completed Kovida, the equivalent ones. So they know it's not about Kovida and equivalent. Those who know the Sarala Sanskritam pretty well, so they are they have the eligibility to read this text. Okay, and there are many concepts that we are going to study later. It will even confuse your basic concepts if you are not strong on them. Okay, that's why if you are still a beginner, do not start with just by seeing the Vyakarna Shastra Pravesha and the Laghu Siddhanta Kaumudi Vyakarna Grantha and it's for beginners. Do not think it is not for absolute beginners. It is for those who already have
strong basics, basic foundation. For them this grantha is recommended. Okay, and Anadita Vyakarana, if you already studied some other Vyakarana Granthas, if you already studied Laghu Siddhanta Kaumadi, or if you already studied Siddhanta Kaumadi, or Kashika, or Bala Manoraman, or Nyasa, or something else, do not start with this, because it will be of the same level, or maybe of a little lower level, based on the Grantha of your which you studied. So ensure that you meet this criteria, and do not take this very light, especially the lower limit, do not take it very light. If you are not really meeting it, please take break and come prepared and resume the course again. So we will have all the videos uploaded on the YouTube. You can watch them anytime later. That's very important, because a lot of Sandhi concepts which we learned earlier, we will do the Sandhi learnings in a different way now. So you better learn all those basic concepts pretty well, then you come back to this level. So that's my recommendation. Alright, I think this completes for today's planned session. And other important thing which I wanted to convey is from today, that we already started the Grantha Dhyanam today. So from today, from this week onwards, we will have some regular abhyasas in our groups. So Adyatana Sankshepaha Laghu Siddhanta Kaumadyaha आरम्भं वयं कृतवन्तः. अद्य मङ्गलाचरणं वयं दृष्टवन्तः नत्वा सरस्वतीं देवीम् इति. पुनः तत्र प्रकरणानि कानि सन्ति, तत्र 6 प्रकरणानि सन्ति. तत्र 4 प्रकरणानि अत्र अस्मिन् वर्गे भवन्ति इति ज्ञातवन्तः. तत्र संज्ञाप्रकरणम्, अच्सन्धिप्रकरणं, हल्सन्धिप्रकरणं, विसर्गसन्धिप्रकरणम्, एवं 4 प्रकरणानि अत्र वर्गे भविष्यन्ति. अग्रे माहेश्वरसूत्राणि इति 14 सूत्राणि वयं दृष्टवन्तः. अग्रे पुनः अनुबन्धचतुष्टयम् इति लघुसिद्धान्तकौमुद्याः अनुबन्धचतुष्टयं किम् अस्ति इति वयं दृष्टवन्तः. तत्र अधिकारी कः भवति, विषयः कः भवति, पुनः प्रयोजनं किं वर्तते, पुनः तत्र कः सम्बन्धः वर्तते इत्यपि वयं दृष्टवन्तः. So we will have exercises based on the topics that we discuss on the class in the subsequent weeks. अस्तु, धन्यवादः. वयम् अग्रिमकक्षायां मिलिष्यामः.